ब्रह्मपुराणम् चतुस्त्रिंशत् अधिक द्विशततमोऽध्यायः आत्यन्तिक लय निरूपणम् व्यास उवाच आध्यात्मिकादि भो विप्रा ज्ञात्वा तापत्रयं बुधः उत्पन्न ज्ञानवैराग्यः प्राप्नोत्यात्यन्तिकं लयम् आध्यात्मिकोऽपि द्विविधः शरीरो मानसस्तथा शरीरो बहुभिर्भेदैर्भिद्यते श्रूयतां च सः शिरो रोगप्रतिश्याय ज्वरशूलभगन्धरैः गुल्मार्षश्वयसुश्वास चर्द्यादिभिरनेकधा तथाक्षिरोगातिसार कुष्ठाङ्गामय सञ्जकैः भिद्यते देहजस्तापो मानसं श्रोतुमर्हत कामक्रोध भयद्वेष लोभमोह विषादजः शोकासूयावमानेर्ष्या मात्सर्याभिभवस्तथा मानसोऽपि द्विजश्रेष्ठास्तापो भवति नैकधा इत्येवम् आधिभिर्भेदैस्तापो ह्याध्यात्मिकस्मृतः मृगपक्षे मनुष्याद्यैः पिशाचोरगराक्षसैः सरीसृपाद्यैश्च नृणां जन्यते चाधिभौतिकः शीतोष्णवातवर्षाम्भो वैद्युताधिसमुद्भवः तापोद्विजवरश्रेष्ठाः कथ्यते चाधिदैविकः गर्भजन्मजराज्ञानमृत् नारकजं तथा दुःखं सहस्रशो भेदैर्भिद्यते मुनिसत्तमाः सुकुमारतनुर्गर्भे जन्तुर्बहुमलावृते उल्भस्संवेष्टितो भग्न पृष्टग्रीवास्ति संहतिः त्यं लकटो तीक्ष्णोष्ण लवणैर्मातृभोजनैः अतित्तापिभिरत्यर्थं भध्यमानोति वेदनः प्रसारणाकुञ्चनादो नागानां प्रभुरात्मनः शक्रुन्मुत् महापङ्कशायी सर्वत्र पीडितः निरुच्छ्वास सचैतन्यः स्मरन् जन्म शतान्यथ आस्ते गर्भेति दुःखेन निजकर्म निबन्धनः जायमान पुरीशाश्रुङ्मूत्र शुक्राविलाननः प्राजापत्येन वातेन पीड्यमाणास्ति बन्धनः अधोमुखस्तै क्रियते प्रबलैसूतिमारुतैः क्लेशैर्निष्क्रान्तिमाप्नोति जठरान्मातुरातुरः मूर्च्छामवाप्य महती संस्पृष्टो बाह्यवायुना विज्ञानभ्रंशमाप्नोति जातस्तु मुनिसत्तमाः कण्टकैरिव तुन्नाङ्गः क्रकचैरिव धारितः पोतिव्रणान्निपतितो धरण्याम्
कृमि को यथा कंडो यने पीचा शक्तः परिवर्तेप्यनीश्वरः स्तनपानादिकाहारं अवाप्नोति परिचया अशुचिस्रस्तरे सुप्तः कीटदंशादिभिस्तथा भक्ष्यमानोऽपि नैवैषाम् समर्थो विनिवारणे जन्मदुःखान्यनेकानि जन्मनोऽनन्तराणि च बालभावे यदाप्नोति आधिभूतादिकानि च अज्ञानतमसा चन्नो मूढान्तःकरणो नरः न जानाति कुतः कोऽहं कुत्र गन्तः किमात्मकः केन बन्धेन बद्धोऽहं कारणं किम कारणं किं कार्यं किमकार्यं वा किं वाच्यं किं न चोच्यते को धर्म कश्च वा धर्मः कस्मिन् वर्तेत वै कथम् किं कर्तव्यम् अकर्तव्यम् किं वा किं गुणदोषवत् एवं पशु समैर्मूढैरज्ञानप्रभवं महत् अवाप्यते नरैर्दुःखम् शिष्णोदरपरायणैः अज्ञानं तामसो भावः कार्यारम्भप्रवृत्तयः अज्ञानिनां प्रवर्तन्ते कर्मलोपस्ततो द्विजाः नरकं कर्मणां लोपात् फलमाहुर्महर्षयः तस्माद् अज्ञानिनां दुःखम् इह चामुत्र चोत्तमम् जरा जर्जर देहश्च शिथिलावयवपुमान् विचलच्चीर्णदशनो वलिस्नायुशिरावृतः दूरप्रनष्टनयनो व्योमान्तर्गततारकः नासा विवर निर्यात रोम पुञ्जश्चलद्वपुः प्रकटीभूत सर्वास्तेर्नत पृष्ठास्ति संहतिः उत्सन्न झठराग्नित्वात् अल्पाहारोऽल्पचेष्टितः उत्सन्न झठराग्नित्वात् अल्पाहारोऽल्पचेष्टितः कृच्छ्रचङ्क्रमणोत्थानशयनासनचेष्टितः मन्दीभवच्छ्रोत्रनेत्र गलल्लालविलाननः अनायत्तये समस्तैश्च करणैर्मरणोन्मुखः तत्क्षणेऽप्यनुभूतानाम् अस्मर्थाः किल वस्तुनाम् सकृदुच्चारिते वाक्ये समुद्भूतमहाश्रमः श्वासकासा मया यास समुद्भूतप्रजागरः अन्येनोत्थाप प्यतेन्येन तथा संवेश्यते जरी भृत्यात्मपुत्रदाराणाम् अपमानपराकृतः प्रक्षीणाखिल शौचश्च विहाराहार संस्पृहः हास्यपरिजनस्यापि निर्विण्णशेषबान्धवः अनुभूतमिवाण्यस्मिन् जन्मन्यात्मविचेष्टितम् संस्मरन् यौवने दीर्घम् निःश्वसेत्यतितापितः
एवमादीनि दुःखानि जराया मनोभूय च मरणेयानि दुःखानि प्राप्नोति शृणोतान्यपि श्लतग्रीवाङ्घ्रिहस्तोत प्राप्तो वेपत्तु नानरः मोहुर्ग्लानित परश्चासो मोहुर्ज्ञान बलान्वितः हिरण्यधान्य तनय भार्या भृत्य गृहादिषु एते कथं भविष्यन्ति यतीव ममताकुलः मर्म विद्भिर्महारोगैः क्रकचैरिव दारुणैः शरैरिवान्तकस्योग्रैश्चिद्यमानास्ति बन्धनः परिवर्तमान ताराक्षी हस्तपादं मुहुक्षिपन् संशुष्यमाण ताल्वोष्ठ कंठो घुर घुरायते निरुद्ध कंठ देशोपि उदान श्वास पीडितः तापेन महता व्याप्त स्तृषा व्याप्तस्तता क्षुधा क्लेशादुत्क्रांति माप्नोति याम यक किंकर पीडितः ततश्च यातना देहं क्लेशेन प्रतिपद्यते एतान्यन्यानि चोग्राणि दुःखानि मरणे नृणां शृणुध्वं नरकेयाणि प्राप्यन्ते पुरुषैर्मृतैः यां यः किंकर पाशादि ग्रहणं दण्डताडनम् यमस्य दर्शनं चोग्रम् उग्रमार्गविलोकनम् करम्भवालुका वह्ने यन्त्रशस्त्रादिभीषणे प्रत्येकं यातनायाश्च यातनादिद्विजोत्तमाः क्रकचै पीड्यमानानां मृषायां चापि ध्याप्यवताम् क्रकचै पीड्यमानानां मृषायां चापि माप्यताम् कुठारे पाट्यमानानां भूमौ चापि निकन्यताम् शोलेष्वारोप्यमाणानां व्यग्रवक्त्रे प्रवेश्यताम् घृध्रै संभक्ष्यमाणानां द्वीपिभेश्चोपभुज्यताम् क्वत्यतां तैलमध्ये च क्लिद्यतां क्षारकर्दमे उच्चान्निपात त्यमानानां क्षिप्यतां क्षेपयन्त्रकैः नरके याणि दुःखानि पापहेतुद्भवानि वै प्राप्यन्ते नरकैर्विप्रास्तेषां संख्या न विद्यते न केवलं द्विजश्रेष्ठा नरके दुःखपद्धतिः स्वर्गेपि पातभीतस्य क्षयिष्णोर्नास्ति निर्वृतिः पुनश्च गर्भो भवति जायते च पुनर्नरः गर्भे विलीयते भूयो जायमानोस्तमेति च जातमात्रश्च म्रियते बालभावे च यौवने यद्यत् प्रीतिकरं पुंसां वस्तु विप्रा प्रजायते तदेव दुःखवृक्षस्य बीजत्वम् उपगच्छति कलत्र पुत्रमित्रादि गृहक्षेत्रधनादिकैः क्रियते न
तथा भोरे सुकं पुंसां यथा सुकम् इति संसार दुःखार्क तापतापित चेतसाम् विमुक्ति पाद पच्चायाम् मृते कुत्र सुखम् नृणाम् तदस्य त्रिविदस्यापि दुःख जातस्य पंडितैः गर्भजन्म जराद्येषु स्थानेषु प्रभविष्यतः निरस्तातिशयाह्लादं सुखभावैकलक्षणम् वेषजं भगवत्प्राप्तेरेका चात्यन्ति किमता तस्मात् तत्प्राप्तये यत्नः कर्तव्यपण्डितैर्नरैः तत्प्राप्तेहेतुर्ज्ञानं च कर्मचोक्तं द्विजोत्तमाः आगमोत्तम विवेकाच्च द्विधा ज्ञानं ततोच्यते शब्द ब्रह्मागममयं परं ब्रह्म विवेकजं अंधं तम इवाज्ञानं दीपवच्चैन्द्रियोद्भवं यता सूर्यस्तता ज्ञानं यद्वै विप्रा विवेकजं मनोरप्याह वेदार्थं स्मृत्वा यन्मुनि सत्तमाः तदेच्च श्राय मामत्र संबंधे गधतो मम तदेत श्रूय तामत्र संबंधे गधतो मम द्वे ब्रह्मणि वेदितव्ये शब्द ब्रह्म परं च यत् शब्द ब्रह्मणि निष्णातः परं ब्रह्मादि गच्छति द्वे विद्ये वै वेदितव्ये इति चातर्वणि श्रुतिः परया ह्यक्षर प्राप्तेर् ऋग्वेदादिमया परा यत्तदव्यक्तमजरम् अचिन्त्यमजमव्ययम् अनिर्देश्यम् रूपं च पाणिपादाद्य संयुतम् वित्तं सर्वगतं नित्यं भूतयोनि मकारणम् व्याप्यं व्याप्तं यतः सर्वं तद्वै पश्यन्ति सूरयः तद्ब्रह्म परमं धाम तद्धेयं मोक्षकाङ्क्षिभिः श्रुतिवाक्योदितं सूक्ष्मं तद्विष्णो परमं पदम् उत्पत्तिं प्रलयं चैव भूतानाम् आगतिं गतिम् वेत्ति विद्याम विद्यां च सर्वाच्यो भगवानिति ज्ञानशक्ति बलैश्वर्य वीर्यतेजांस्य शेषतः भगवच्चब्दवाच्यानि विना हेयैर्गुणाधिभिः सर्वाणि तत्र भूतानि निवसन्ति परात्मनि भूतेषु च स सर्वात्मा वासुदेवस्ततः स्मृतः उवाचेदं महर्षिभ्यः पुरा पृष्टप्रजापतिः तामव्याख्यामनन्तस्य वासुदेवस्य तत्त्वतः भूतेषु वसतेयोऽन्तर्वसन्त्यत्र च तानि यत् धाता विधाता जगतां वासुदेवस्ततः प्रभुः स सर्वभूत प्रकृतिर्गुणांश्च दोषांश्च सर्वान् सगुणो ह्यतीतः अतीत सर्वावरणो किलात्मा
तेनावृतं यद्भुत्वनान्तरालम् तेनावृतं यद्भुवनान्तरालम् समस्तकल्याणगुणात्मको हि स्वशक्तिलेशाद्धृतभूतसर्गः इच्छागृहीताभिमतो हृदेहः संसादिताशेष जगद्धितोऽसौ तेजो बलैश्वर्य महावरोधः स्ववीर्यशक्त्याधिगुणैकराशिः परपराणां सकलान यत्र क्लेशादयः सन्ति परापरेशे स ईश्वरो व्यष्टि समष्टिरूपो व्यक्तस्वरूप प्रकटस्वरूपः सर्वेश्वरः सर्वदृक् सर्ववेत्ता समस्तशक्ति परमेश्वराख्यः संज्ञायते येन तदस्तदोषं शुद्धं परं निर्मलमेकरूपम् सन्दृश्यते वाप्यत गम्यते वा तज्ज्ञानमज्ञानमतोऽन्यदुक्तम् तज्ज्ञानमज्ञानमतोऽन्यदुक्तम् इति श्रीब्राह्मी महापुराणे चतुस्त्रिंशदधिकद्विशततमोऽध्यायः।